अभिवादये। अहमस्मि सुनीलः जोशी। नूतनवर्षस्य अवसरे प्रधानमन्त्री श्री नरेन्द्र मोदी देशस्य कृषकेभ्यः उपायनी करिष्यति। प्रधानमन्त्री श्री नरेन्द्र मोदी कृषक सम्मान निधेः 20,000 कोटि रूप्यकाणि 10 कोटि कृषकेभ्यः वितरिष्यति। पंचदश वर्षतः 18 वर्षवयोमितेभ्यः किशोरेभ्यः सूच्यौषधकृते कोविन् पोर्टल इत्यत्र अद्य पञ्जीकरणम् आरभते। सूच्यौषधकेन्द्रे अपि भविष्यति पञ्जीकरणस्य सुविधा उपलब्धा। शिक्षामन्त्री धर्मेन्द्र प्रधानः अद्य 100-दिनव्यापी पठेत् भारतम् अभियानस्य अद्य करिष्यति शुभारम्भम्। विद्यार्थिनां शिक्षणस्तरे परिष्कारः अस्य उद्देश्यम्। समस्ते देशे ओमिक्रॉन संक्रमणं संकटम् एधितम्। अधुना यावत् 23 राज्येषु केन्द्रशासितप्रदेशेषु च ओमिक्रॉन प्रकारस्य प्रकरणानि समेध्य सहस्राधिकानि जातानि। भारतीय क्रिकेट दलम् अस्मिन् समये दक्षिणाफ्रिका देशस्य यात्रायाम् अस्ति। स्पर्धात्रय्याः श्रृङ्खलायाः अनन्तरम् एव भारतीय दलम् एतावदेव स्पर्धानाम् एकदिवसीय श्रृङ्खलां खेलिष्यति। चयनकर्तृभिः शुक्रवासरे एतदर्थम् 18 सदस्यीयं दलं घोषितम्। नमस्कारः। अत्र भवतां स्वागतम् एतस्मिन् वार्ता संस्करणे। अथ वार्ताः। नूतनवर्षस्य अवसरे प्रधानमन्त्री नरेन्द्र मोदी देशस्य कृषकेभ्यः उपायनी करिष्यति। उपायनानि प्रधानमन्त्री श्री मोदी कृषक सम्मान निधेः 20,000 कोटि रूप्यकाणि 10 कोटि कृषकेभ्यः वितरिष्यति। श्री मोदी 1,50,300 मितेभ्यः कृषक संघटनेभ्यः अपि 14 कोटि रूप्यकाणाम् अनुदानम् अपि वितरिष्यति। कृषक सम्मान निधितः अधुना यावत् 60,00,000 कोटि रूप्यकतः अपि अधिकं धनं कृषकाणां वित्तीय कोषीय लेखासु सन्ति साक्षात् प्रेषितानि। प्रधानमन्त्री श्री नरेन्द्र मोदी ट्वीट सन्देशे सूचनाम् अप्रयच्छन् अलिखत् यत् नववर्षस्य 22,200 प्रथमदिनं देशस्य अन्नदातृजनेभ्यः समर्पितं भविष्यति। मध्याह्ने 12:30 वीडियो कॉन्फ्रेंसिंग इति माध्यमेन प्रधानमन्त्री कृषक सम्मान निधेः 10मवारं धनहस्तान्तरणस्य सौभाग्यं प्रारप्स्यते। एतद् अन्तर्गतं 20,000 कोटि रूप्यकाणां प्रदानेन 10 कोटितः अधिक कृषकपरिवाराः लाभान्विताः भविष्यन्ति। समस्तेऽपि विश्वे व्यावहारिक नूतनवर्षस्य स्वागतं ह्यः अतिशय उल्लासपूर्वकं विहितं जनैः। भारतदेशे अपि नैकेषु नगरेषु कोविड नियमानां दिङ्निर्देशानां च पालनपूर्वकं नववर्षस्य स्वागतोल्लासः विहितः। यद्यपि कोरोना महामार्याः कारणेन अस्मिन् वर्षे कतिपयैः राज्यैः सार्वजनिककार्यक्रमेषु प्रतिबन्धः प्रवर्तितः आसीत्। नववर्षस्य पूर्वसन्ध्यायां जम्मूकश्मीरस्य पुंछ सीम्नि BSF इति सीमसुरक्षाबलस्य भटैः नववर्षस्य अभिनन्दनं कृतम्। तत्रैव गुजरातस्य कच्छ मध्ये अपि सीमसुरक्षाबलस्य भटैः नववर्षस्य स्वागतोल्लासः परिपालितः। अस्मिन् अवसरे सर्वादौ मन्दिरं पुष्पैः सुसज्जीकृतम्। सीमसुरक्षाबलस्य भटैः समस्तदेशाय नववर्षस्य शुभकामनाः प्रदत्ताः। राष्ट्रपतिः श्री रामनाथ कोविन्दः नववर्षस्य पूर्वसन्ध्यावसरे देशवासिभ्यः शुभकामनाः दत्तवान्।
देशस्य समाजस्य च प्रगतेः अभियाने योगदानस्य संकल्पार्थम् अपि अमुना जनाः समाकारिताः। राष्ट्रपतिना निज संदेशे आशा अभिव्यक्ता यत् नववर्षम् अस्माकं जीवने शान्तिं, समृद्धिं, सौहार्दं चेति सद्भावनाः सुदृढीकरिष्यति। अस्मिन् अवसरे अस्माभिः देशस्य समाजस्य च प्रगतौ योगदानस्य संकल्पः स्वीकर्तव्यः। नववर्षस्य उल्लासपूर्णे अवसरे अहं भारते विदेशेषु च निवसद्भ्यः देशवासिभ्यः वर्धापनानि शुभकामनाश्च प्रयच्छामि। आशां च करोमि यत् एतद् नववर्षं भवतां जीवने प्रसन्नतां, सुस्वास्थ्यं, सफलतां, समृद्धिं च आनेष्यति। देशे कोरोनारोधी सूच्यौषध वितरणाभियाने नूतना कीर्तिमत्ता स्थापिता जाता। देशे सम्प्रति यावत् 45,उत्तर-1कोटितः अधिकेभ्यः कोरोनारोधी सूच्यौषधानि सन्ति वितरितानि। केन्द्रेण राज्यानि केन्द्रशासितप्रदेशाश्च परीक्षणक्षमतायाः पूर्ण उपयोगपूर्वकं कोविड परीक्षणम् एधितुं निर्दिष्टानि। भारते अस्मिन् समये 3,000,000 परीक्षणप्रयोगशालाः कार्यरताः सन्ति। देशे प्रतिदिनं 20,00,000 कोविड परीक्षणसामर्थ्यमस्ति। स्वास्थ्यसचिवः राजेशभूषणः, भारतीयायुर्विज्ञानानुसन्धानपरिषदः महानिदेशकः डॉक्टर बलराम भार्गवः सर्वेषु राज्येषु केन्द्रशासितप्रदेशानां च मुख्यसचिवेभ्यः अस्मिन् विषये पत्रं विलेखितमस्ति। राष्ट्रपतिभवनं, राष्ट्रपतिभवनसङ्ग्रहालयश्च सर्वसाधारणजनेभ्यः अद्य आरभ्य आगामि सूचनां यावत् पिहितम् एव स्थास्यति। राष्ट्रपति सचिवालयेन प्रोक्तं यत् कोविड संक्रमण प्रसारं वीक्ष्य सुरक्षादृशाः एषः निर्णयः स्वीकृतः। चेंज ऑफ गार्ड इति समारोहः अपि आगामि सूचनां यावत् स्थगितं भविष्यति। राष्ट्रपतिभवनं सर्वसाधारणजनेभ्यः आगामि सूचनां यावत् पिहितम्। शिक्षामंत्री धर्मेन्द्र प्रधानः अद्य शतदिनव्यापी पठेत् भारतम् अभियानस्य अद्य करिष्यति शुभारम्भः। विद्यार्थिनां शिक्षणस्तरे परिष्कारः अस्य उद्देश्यम्। अस्य अभियानस्य अन्तर्गतं बालकेषु रचनात्मकता, विवेचनात्मकता, शब्दावली, मौखिक लिखित अभिव्यक्तियोग्यता च विकसिताः करिष्यन्ते। प्रधानमंत्री श्री नरेन्द्र मोदी श्वः मेरठस्य यात्रां करिष्यति। तत्र असौ मेजर ध्यानचंद खेल विश्वविद्यालयस्य आधारशिलां स्थापयिष्यति। एषः विश्वविद्यालयः मेरठस्य सरधना उपनगरस्य सलावाकैली ग्रामयोः स्थापितः क्रियते। सद्य एव संस्कृतभाषा क्षेत्रे साहित्य अकादेमी पुरस्कार घोषणा जाता। महाकवये विन्ध्येश्वरी प्रसाद मिश्रवर्याय प्रदास्यते 21-2000 साहित्य अकादमी पुरस्कारः। विन्ध्येश्वरी प्रसाद मिश्र विरचितः कविता संग्रह सृजति शंखनादं किल कविता साहित्य अकादमी पुरस्कारस्य चितः अस्ति। विन्ध्येश्वरी प्रसाद मिश्रवर्यः काशी हिंदू विश्वविद्यालयस्य पूर्वाचार्यः अस्ति, येन अनेके सुललितकाव्यग्रन्थाः संस्कृत साहित्य श्रीवर्धने विरचिताः सन्ति। साहित्य अकादमी द्वारा एतस्मै पुरस्कारस्वरूपं 1,00,000 रूप्यकाणां राशिः प्रदास्यते। साहित्य अकादमी युव पुरस्कार घोषणा अपि जाता, यस्यां युवविदुष्यै डॉक्टर श्वेतपद्मा शतपथी वर्यायै प्रदास्यते साहित्य अकादमी युव पुरस्कारः। डॉक्टर श्वेतपद्मा शतपथी वर्यया विरचितः कथा संग्रह कथाकल्पलता साहित्य अकादमी युव पुरस्कार स्वरूपं चितः अस्ति। अस्यै साहित्य अकादमी द्वारा 50,000 रूप्यक राशिः पुरस्काराय प्रदास्यते। साहित्य अकादमी बाल साहित्य पुरस्कार घोषणा अपि जाता। संस्कृत विदुष्यै आशा अग्रवाल वर्यायै प्रदास्यते साहित्य अकादमी बाल साहित्य पुरस्कारः। कथा माधुरी इति कथा संग्रहाय आशा अग्रवाल वर्यायै प्रदास्यते अयं पुरस्कारः। वाराणसीस्थ संस्कृत साहित्य समुत्थानपरं प्रत्नकीर्ति प्राच्यशोध संस्थानं संपूर्ण भारतात् संस्कृत विदुषां कृतित्वं युव साहित्यकारेभ्यः प्रेरणा प्रदानार्थं करोति विशेषं यत्नम्।
अनेन संस्थानेन विगत कतिपयमासेभ्यः दृश्यश्रव्यमाध्यमेन आयोजिताः सन्ति संस्कृतविद्वन्मूर्धन्यैः सह प्रेरणास्पदाः नवीनकाव्यसर्जनापराः कार्यक्रमाः। एतेषु कार्यक्रमेषु चिताश्च व्याख्यानविषयाः आवर्जयन्ति संस्कृतयुवजनान् संस्कृतसमुत्थानार्थम्। संस्थानेन अनेन कीर्तिशेषाणां संस्कृतविदुषाम् अपि कृतित्वं स्मर्यते स्वकीयेषु कार्यक्रमेषु सदैव। 20-विंशतिशततमवर्षाय साहित्य अकादेमी द्वारा कार्यक्रमे अस्मिन् अनुवादपुरस्काराः राजधान्यां प्रदत्ताः। कार्यक्रमे अस्मिन् संस्कृतसाहित्यश्रीवर्धनाय डॉक्टर मंजूषा कुलकर्णीवर्या पुरस्कृता। महाराष्ट्रीय संस्कृत विदुषी द्वारा डॉक्टर प्रकाश आमटे विरचितस्य प्रकाशमार्ग इति मराठी भाषीयं प्रसिद्ध आत्मकथा पुस्तकं संस्कृतभाषायाम् अनूदितम्। प्रकाशमार्गाः नामके अस्मिन् पुस्तके अप्रतिमसामाजिककार्यकर्तुः संघर्षस्य सामाजिकनिष्ठायाश्च प्रकाशनमस्ति। डॉक्टर प्रकाश आमटे वर्यस्य संजातस्य संस्कृतानुवादकार्याय पुरस्कृता डॉक्टर मंजूषा कुलकर्णी हिंदी मराठी भाषयोः अपि समानाधिकारेण वैचारिकलेखनकार्यार्थं स्मर्यते एवञ्च सा करोति नित्यं संस्कृत अनुवादकार्यम्। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।